पंचपादिका विवरणे प्रथम वर्णके अविद्यायाः स्वरूप विषये विचारः प्रचलति। अविद्यायाः भावरूपत्वे प्रत्यक्षादीनि प्रमाणानि सन्ति इति अभिप्रायः। प्रथमं प्रत्यक्ष प्रमाणं प्रदर्शितं अनन्तरं अनुमानं ततः अर्थावतिरपि प्रदर्शितः। अतः भावरूप अविद्यायाः स्वीकरणे किं प्रयोजनम् इत्यत्र किञ्चित् अत्रैव उच्यमानाः आचार्याः विशुद्धब्रह्मात्मनि इत्यादि विशुद्धब्रह्मात्मनि शुक्तिकायां च अहङ्काररजताध्यास अर्थ अनात्मकस्य अध्यासस्य अर्थज्ञानात्मकस्य मिथ्याभूतस्य मिथ्याभूतमेव किञ्चिदुपादानकारणं भवति। यत्र अर्थः अपि मिथ्या ज्ञानमपि मिथ्या भवति चेत् तस्य कारणम् उपादानं यत् स्वीक्रियते तदपि मिथ्या एव भवेत् इत्यर्थः। अत एव अध्यासभाष्ये मिथ्या इति भवितुं युक्तम्, मिथ्याज्ञानमेव इति, मिथ्या इति विशेषितम् अज्ञानम्। तो मिथ्याध्यासः एव तथाविदज्ञानोपादानं कारणमन्तरेण अनुपपद्यमानः कार्यरूपेण अध्यासः दृश्यते। किन्तु अध्यासेन किमपि कार्यं न भवति, अध्यास स्वयमेव कार्यम्। किन्तु दुःखानुभवः अस्माकं निवारणीयः। दुःखानुभवस्य निवृत्तये यदा कारणं पश्यामः, केन कारणेन दुःखप्राप्तिः, केन उपायेन तस्य निवृत्तिर्भवति इति चिन्तयामः, तदा क्रमशः अध्यासादिकं भवन्ति इति ह्यस्तने विचारितम्। अतः अत्र एवं निर्णयः, मिथ्याज्ञानस्य मिथ्यार्थस्य कारणमपि मिथ्या भवेत् इति द्योतयितुं सूचयितुम् अत्र मिथ्याज्ञानम् इत्युक्तम्, अध्यासः मिथ्या भवितुम् अर्हति इत्युक्तम्। अतः मिथ्याध्यास एव तथाविध ज्ञानोपादानम् तथाविध अज्ञानोपादानं कारणमन्तरेण तथाविधमेव अज्ञानम् उपादानकारणं भवति। एवमेव अत्र अज्ञानस्य स्वरूपविषये वेदान्तसिद्धान्तस्य यः निर्णयः अत्र प्रदर्शितः। अतः तादृशम् अज्ञानं कल्पनीयं, तत् कल्पयति इत्युक्तम्। अनन्तरम् अग्रे अत्र प्रश्नः, आगामी वाक्यविषये प्रश्नः, ननु येन यस्य अतिशयः उत्पद्यते स एव तस्य विषयः इति। अयं प्रत्ययः येन सम्बन्धेन करणेन वा यत्र अतिशयः, कोऽपि अतिशयः उत्पद्यते स तस्य विषयः भवति। विषयः इत्युक्ते तेन तस्य सम्बन्धः इति। यदा अग्नेः विषयः इत्युक्ते अथवा चक्षुषः विषयः इत्युक्ते विषयविषयिणोः सम्बन्धः जायते, अनन्तरं तस्य अतिशयः उत्पद्यते। यत्र अतिशयः एव नास्ति, अतिशयः इत्युक्ते किमपि परिणामं रूपान्तरादिकं परिणामः यत्र नास्ति, तत्र विषयसम्बन्धेन किमपि प्रयोजनं नास्ति। इदानीं किं विचारयामः, इतोपि अधिगम्भीरविचारः, अज्ञानस्य विषयः कः इति। अज्ञानम् आवरणं करोति इति जानीमः। इदानीम् अज्ञानम् आवरणं कुत्र करोति, आवरणप्रवृत्तिः कुत्र अस्ति,
बाह्य विषयेषु वा आत्मनि वा इति। अत्र परीक्षां कुर्मः, तो प्रथमं विषयसम्बन्धस्य ज्ञानस्य विषयः कः, यत्र अतिशयः उत्पद्यते इति किमपि परिणामः जायते, परिवर्तनं जायते, तत्रैव विषयसम्बन्धः इति। ज्ञानस्यापि विषयः भवति, अज्ञानस्यापि विषयः भवति, तो विषयं विना ज्ञानाज्ञाने न भवतः। अतः येन यस्य अतिशयः उत्पद्यते सतस्य विषयः इति नियमः, प्रसिद्धः नियमः, सर्वैः वादिभिः अङ्गीकृतः नियमः। एवं वाक्यं, प्रतिज्ञावाक्यं नियमविषये अस्ति। अतः अत्र इदानीं विषय अन्वेषणे आत्मा वा भवेत्, कर्तारूपेण ज्ञान ज्ञातारूपेण आत्मा भवेत् विषयः ज्ञानस्य, अथवा ये विषयाः सन्ति तानपि योजयितुं शक्नुमः। तो विषयाः ये बहिर्विषयाः सन्ति तानपि योजयितुं शक्नुमः। अतः अग्रे न च अज्ञानेन अनात्मनि आवरण अतिशय जन्म, वाक्यं पश्यन्तु, अज्ञानेन अनात्मनि आवरण अतिशय जन्म। अज्ञानस्य कारणं कार्यमस्ति, प्रथमं कार्यं वक्तुं शक्यते आवरणं, आवृणोति विषय, ज्ञानम् आवृणोति, यथार्थं विषयम् आवृणोति, तदेव अनन्तरम् अयथार्थं विषयं पश्यामः। अयमस्माकं सर्वेषाम् अनुभवः, यस्य अज्ञानकृता प्रवृत्तिरस्ति, यदा रज्जुसर्पादौ, तत्र प्रथमम् आवरणमिव पश्यामः। इत्युक्ते आवरण इत्युक्ते आवरणं नाम किमपि वस्तु तत्र अस्ति न, आवरणं नाम पदार्थः नास्ति तत्र, किन्तु रज्जुं न पश्यामः, उद्घाटिते अपि नेत्रे, उन्मीलिते अपि नेत्रे, प्रकाशादिक आवश्यक किञ्चित् प्रकाशादिकमस्ति अन्धकारे सत्यपि, तदेव तत्र किमपि अस्पष्टं पश्यति। अतः यदस्पष्टं पश्यामः, अस्पष्टं वस्तु पश्यामः, तत्र किमपि आवृतमिव, रज्जुसर्पस्थले एवं भवति अन्धकारस्य सत्त्वात्, किन्तु शुक्तिकारजदादौ अन्धकारोऽपि नास्ति तत्र, अन्धकारं विनापि तत्र शुक्तिकायां रजतादिदर्शनं भवति। अतः किं वक्तव्यमित्युक्ते, शुक्तिका स्पष्टतया पश्येत् किन्तु इदानीं न पश्यामः, तत्र कारणं किम्, उन्मीलितेऽपि नेत्रे किमपि आवरणमिव जातम्, अत एव तद्वस्तु शुक्तिकादि तत्र नास्ति इति भानं, स्पष्टतया अभानं, नास्ति इति न, स्पष्टतया अभानं, किञ्चित् आवृतमिव। यदा आवरणे वस्त्रादिना आवृते वस्तुनः वस्तुनि, तद्वस्तु किमस्ति इति दर्शनं न भवति, वस्त्रादिना आवरणं करोति चेत्, आच्छादनं करोति चेत्, इदा बहिः ये पदार्थाः सन्ति तान् न पश्यामः, कुत इत्युक्ते आवरणमस्ति, काञ्चादिकम् आवरणमस्ति, अन्यत् किमपि आवरणं भवेत्, तदा आवरणम् आवरणमिव कार्यं भवति इति कृत्वा आवरणमिति वदामः। साक्षात् आवरणमेव वस्त्रादिसमानं तत्र अस्ति इति न, यतः केचन एवं वदन्ति अविद्या अन्धकाररूपा तमरूपा इति, तम इति इत्युक्ते अन्धकारात् इव अथवा घनान्धकार इव कृष्णवर्णं किमपि अस्ति इति न, तत्र तमः इत्युक्ते ज्ञानसहकारिकारणं न प्रवर्तते, ज्ञानं न उत्पद्यते इत्येव अर्थः।
यत्र ज्ञानं न उत्पद्यते तत्र तम प्रवर्तते इति वदामः। अदेव उद्भूतेऽपि प्रकाशे, इदानीं मध्याह्ने उद्भूतेऽपि प्रकाशे सुक्तिकादौ प्रतिदं पश्यामः, अन्यदन्यत्वेन जानीमः। तत्र कारणं किम्? अन्धकारादितमः कारणं न, प्रकाश प्रचुरप्रकाशः। यदा प्रचुरप्रकाशे अपि एवं पश्यामः, अतः एवं वक्तुं शक्यते तमः इति अन्धकार आवरणम् अज्ञानमिति अन्धकाररूपेण कृष्णवर्णमस्ति इति न, ज्ञानस्य आवरणं भवति इत्येव अर्थः। यदार्थं वस्तुं न पश्यामः, वस्तुनः ज्ञानं न भवति, अत एव अज्ञानेन आवरणं भवति इति व्यवहारः प्रचलत्। अज्ञानेन अनात्मनि आवरणम्, इदानीं प्रथमपक्षः स्वीक्रियते, अज्ञानस्य आवरणम् आत्मनि भवति वा अनात्मनि भवति वा। अत्र अनात्मानं स्वीकुर्मः, अनात्मवस्तुनि आत्मन अज्ञानस्य आवरणं भवति इति। अनात्मवस्तुनि इत्युक्ते आत्मा अहम् इति प्रत्ययः यत्र अस्ति तद्भिन्नः युष्मदस्मत्प्रत्ययगोचरयोः विषयविषयिणोः। युष्मत्प्रत्ययगोचराः ये सन्ति, एते सर्वे अनात्मानः इति वदामः, इदानीं तथैव स्वीकुर्मः। घटादिविषयाः बाह्यविषयाः अनात्मानः, कुतः? युष्मत्प्रत्ययविषयत्वात्। अस्मत्प्रत्ययविषयः तत्र नास्ति, अयं घटः इति व्यवहारः, अहं घटः इति व्यवहारः नास्ति, इदं पुस्तकमिति व्यवहारः, अहं पुस्तकम् इति व्यवहारः नास्ति, अत एव युष्मत्प्रत्ययगोचरत्वात् अनात्मानः सन्ति ते। तेषु अनात्मसु अज्ञानस्य सम्बन्धेन आवरणे जाते अतिशयः किमपि उत्पद्यते न वा इति चिन्तनीयम्। आवरणे जाते अतिशयः किमपि उत्पद्यते वा? इदानीं दृष्टान्तं पश्यन्तु, शुक्तिकारूपेण न पश्यामः, अपि तु शुक्तिकायां रजतं पश्यामः, रजत आकारज्ञानं जातम्। तत्र शुक्तिका आवृता, आवृता वा न वा? शुक्तिका आवृता, शुक्तिकाया अस्ति बहिः, सा आवृता वा न वा? आवृता इत्युक्ते तत्र आवृतः, आवृता शुक्तिका इति वदामः। हा, एवम् उक्ते तत्र किमपि अतिशयः भवेत्, कोऽपि अतिशयः, किमपि परिणामं विना, किमपि परिणामं, किञ्चिदपि परिणामं विना तत्र शुक्तिकाया आवरणसत्त्वं किं प्रमाणम्? शुक्तिकायाम् आवरणमस्ति, कस्य? अज्ञानस्य आवरणमस्ति इति किं प्रमाणम्? अत्रैव भ्रमः सर्वेषां वेदान्तिनां। यदि सम्प्रदायप्रक्रियया वेदान्तं न पठामः, एतत् सर्वं स्पष्टतया ज्ञातुं न शक्नुमः। इदानीं शुक्तिका, यत एव आत्मनि दोष आरोपणं केनापि न क्रियते, अहं तु शुद्धः निर्दुष्टः, सर्वदा सर्वदैव अहं शुद्धः, सर्वथा एव, सर्वदा सर्वथैव, सर्वप्रकारेणापि अहं शुद्धः, मम कोऽपि दोषः नास्ति इत्येव सर्वेषाम् अस्माकम् आशयः, अन्तराशयः। इदानीं रज्जौ सर्पं पश्यामः, शुक्तिकायां वा रजतं पश्यामः, तत्र दोषारोपणं कुत्र भवति? कदापि आत्मनि न भवति। ओ, रज्जु तत्र आसीत्, स्पष्टप्रकाशः नासीत्, अन्धकारः आसीत्, एतत् सर्वं कारणमस्ति, अतः अहं पश्यामि इत्येव वदामः। एवमेव सर्वेषां व्यवहारः एवमेव भवति। इदानीं शुक्तिकायामपि तथैव, किमपि कारणं वदेत्, शुक्तिका अतीव दूरे
अतः स्पष्टतया ज्ञानं नासीत् सुक्तिका आवृता आसीत् तथा अन्यम् अन्यत्वेन अतस्मिन् तद्बुद्धिर जादा इत्यादिकं सुक्तिकादौ भ्रमस्थले वस्तुनि सुक्तिकादौ आवरणस्य आरोपं कुर्मः एवम् आरोपः भवति किन्तु तत् सत्यं न सर्वधा विरुद्धमेव कुत इत्युक्ते यस्मिन् क्षणे भवन्तः शुक्तिकायां रजतं पश्यन्ति तस्मिन्नेव क्षणे अन्यः शुक्तिकामेव पश्यति न तु रजतं द्वौ पश्यतः शुक्तिकां द्वौ पश्यतः किं कुरुतः एकः शुक्तिकायां रजतं पश्यति कुत इत्युक्ते तस्य रजते अतीव आसक्तिः अतः सः शुक्तिकायां रजतं पश्यति अन्यः तत्रैव तिष्ठति तस्मिन्नेव क्षणे स तु शुक्तिकामेव पश्यति यदार्थं शुक्तिकामेव पश्यति इदानीं शुक्तिकायाः आवरणमस्ति चेत् द्वौ अपि शुक्तिकां रजत्वेनैव पश्येत न तु एकः शुक्तिकारूपेण अन्यः रजतरूपेण पश्येत् अतः शुक्तिकायाम् आवरणं नास्ति इत्येव निश्चयः एवमेव सर्पस्थलेपि भवति एकः सर्पं पश्यति अन्यः अन्यत् पश्यति एक अन्यः विचक्षणः विवेकी तु रज्जुमेव पश्यति अन्यत् किमपि न तस्मिन्नेव क्षणे बहूनां दर्शनविषये विचारयामः अतः विषये बाह्यविषये अज्ञानस्य सम्बन्धः एव नास्ति इति वदामः अज्ञानस्य आवरणं बाह्यविषये कदापि न भवति बाह्यविषयाणाम् अज्ञानस्य च को सम्बन्धः कोऽपि न अतः अज्ञानेन अनात्मनि आवरण अतिशय जन्म न आवरणेन अतिशयः किमपि भवेत् अतिशयः किमपि न शुक्तिका तु शुक्तिकारूपेणैव तिष्ठति अपरिवर्तनं कृत्वा स्वं रूपम् अतः तत्र अज्ञानस्य सम्बन्धः अस्ति इति कथने कोऽपि किमपि प्रयोजनं नास्ति किं प्रयोजनं अतः एते विषयाः सन्ति पट घटपटादयः इदानीम् अज्ञानस्य सम्बन्धः एतैः अस्ति वा एतद् वेदान्तं सर्वं ये पटवस्त्रादिकं सर्वे शृण्वन्ति सर्वे ये दारु आदि सर्वं किञ्चिदस्ति अस्माकं समक्षे सर्वं शृण्वन्ति बहुकालात् वेदान्तम् अपि ते शृण्वन्ति किन्तु किं प्रयोजनं किमपि प्रयोजनं नास्ति अज्ञानमेव नास्ति इति तस्य निवारणं न भवति अतः निर्जीवाः निर्जीवाः तेषां विषयाणाम् अन्येषां विषयाणाम् अज्ञानसम्बन्धः नास्त्येव अतः युष्मत्प्रत्ययगोचरे तत्र युष्मत्प्रत्ययगोचरविषयाणां तत्र किञ्चित् भेदः अस्ति तद् अग्रे कुर्मः इदानीं तु युष्मत्प्रत्ययगोचरविषयाणाम् अनात्मनाम् आवरण अतिशयजन्म नास्ति इति कृत्वा तत्र अज्ञानस्य सम्बन्धः नास्ति इति वदामः एतत् निश्चयं खलु किं निश्चयं हा बाह्यविषयाणाम् अनात्मविषयाणाम् अतिशयः अज्ञानेन किमपि अतिशयः नास्ति इति कृत्वा तत्र आवरणमपि नास्ति अतः बाह्यविषये आवरणं नास्ति तथैव ज्ञानेनापि बाह्यविषयाणां सम्बन्धः नास्ति यथा अज्ञानेन सम्बन्धः नास्ति तथैव ज्ञानेनापि सम्बन्धः यत्र अज्ञानस्य सम्बन्धः अज्ञानमस्ति तत्रैव ज्ञानं प्रवर्तेत यः कोऽपि न जानाति तस्यैव जिज्ञासा जिज्ञासमानः अनन्तरं ज्ञायते अतः कारणान्तरे अतः अज्ञानेन अनात्मनि आवरण अतिशयः नास्ति अतः रज्जौ सर्पादिदर्शने रज्जोः दोषः कोऽपि न तत्र रज्जु तु निर्दुष्ट दोषसम्बन्धः तत्र नास्त्येव किन्तु तत्र दर्शनं भवति
अस्माकमेव दर्शनं भवति एवमस्ति प्रमाणाभावात् इत्युक्तं हेतुः यदा अज्ञानेन अनात्मनि आवरण अतिशय जन्म अस्ति इत्यत्र प्रमाण एव नास्ति अतः एवं भवितुं नार्हति प्रमाणाभावात् कथं साधयितुं शक्यते इदानीं रज्जौ वा शुक्तिकायां वा अन्यत्र वा शरीरादौ अपि अध्यासे तु शरीरादौ अपि भवति अन्यत्र वा अज्ञानमस्ति अज्ञान आवरणमस्ति इति प्रमाणेन साधयितुं न शक्नुमः केमपि प्रमाणं तत्र न प्रवर्तते अतः शरीरे आत्मबुद्धिः इदानीं शरीरे आत्मबुद्धिः मुख्यः वर्तते प्रथमदृष्ट्या तु शरीरे आत्मबुद्धिः तु शरीरे आत्मबुद्धिरपि इदानीं शरीरं तस्य कारणं भवति वा अन्यद्वा भवति वा इति चिन्तनीयम् अज्ञानं कुत्र भवति इति अज्ञानमस्ति इति निश्चितं भावरूपम् अज्ञानं शक्तिरूपेण अस्ति इत्यादिकं पूर्वमुक्तं किन्तु अज्ञानस्य इदानीं स्थानं किं कुत्र तिष्ठति अज्ञानम् इत्येव चिन्तनं वस्तुद्वयमस्ति आत्मा च अनात्मा च विषयः विषयी च एवं तत्र विषये प्रमाणाभावात् अज्ञानसम्बन्धः तत्र आवरणादि अतिशयः नास्ति इति कृत्वा अज्ञानसम्बन्धः नास्ति इत्येव अर्थ अनुपत्तेश्च द्वितीयः हेतुः प्रयोजन अनुपपत्तिः विषये अज्ञानम् आवरणं च स्वीकृत्य अङ्गीकृत्य किमपि प्रयोजनं न भवति अतिशयः एव नास्ति इति प्रयोजनं किं भवति यत्र अतिशयः जायते पूर्वस्याः स्थितेः अनन्तरा स्थितिः या भवति सा कार्यकर्त्री भवति चेत् तत्र अतिशयः जातः इति वक्तुं शक्यते यदा वृक्षारोपणे प्रथमं बीजरूपेण अस्ति अनन्तरं बीज तदनन्तरं बीजः वृक्षरूपेण परिणमति अतः बीजस्य परिणामे अतिशयः दृश्यते अतः कार्यं जातम् अतिशयः भवति चेत् कार्यं भवति इति वक्तुं शक्यते अतिशय एव न भवति किमपि अतिशयं तदवस्थमेव भवति इति कार्यं तत्र प्रचलति इति वक्तुं न शक्यते अतः भ्रमदर्शने यथार्थदर्शने अपि द्वयोरपि स्थित्योः वस्तुतो अधिष्ठानं वस्तु एकमेव एकरूपेणैव तिष्ठति वस्तुनः भेदः नास्ति अतः अर्थ अनुपपत्तेः अर्थ यत् किमपि प्रयोजनं नास्ति विषये अस्ति इति प्रयोजनं नास्ति विषये आवरणमस्ति अज्ञानमस्ति इति प्रयोजनं नास्ति अतः यत्र दोषः दुःखादि अनुभवः तत्र विषयाद् अतिरिक्तं किमपि भवेत् बाह्यविषयात् अतिरिक्तं किमपि तस्य अनुभवकर्ता भवेत् अनुभविता भवेत् एवं चिन्तनीयं यतः यत्र प्रयोजनमुत्पद्यते पूर्वोत्तर अवस्थायाः प्रयोजनमुत्पद्यते तत्रैव तदङ्गीकार्यम् अन्यत्र न एवं सर्वत्र पश्यामः न तावत् अवगते नीलार्थे तत्र आवरणकृत्यम् अवगन्तुं शक्यते इदानीं न तावत् अवगते नीलार्थे नील अर्थः विषयः कृष्णवर्णः नील इत्युक्ते कृष्णवर्णः तावत् अवगते नीलार्थे अवगते इत्युक्ते ज्ञाते विषये ज्ञाते अवगते नीलार्थे आवरणकृत्यम् अवगन्तुं शक्यते तत्र आवरणकार्यं किमिति ज्ञातुं शक्यते वा न आवरणकार्यं किमिति न ज्ञातुं शक्यते विषयस्य ज्ञानम् अभवत् स विषयः कृष्णवर्णः कृष्णवर्णः कृष्णः विषयः कृष्णस्य विषयस्य ज्ञानम् अभवत् अवगतं ज्ञानम् अभवत् कृष्णवर्णेन तत्र आवरणम् अभवत् किम् कृष्णवस्त्रमस्ति कृष्णवस्त्रं पश्यामः कृष्णवस्त्रस्य ज्ञानम् अभवत् इदानीं कृष्णवस्त्रम् आवृतं वा अनावृतं वा कृष्णवस्त्रम् आवृतं वा अनावृतं वा न आवृतं
कुतः कृष्णवस्त्रम अनावृतम, कुतः कारणम किम? हाँ तो जानादि इत्येव ज्ञानमस्ति इत्येव, यदि आवरणं भवेत् चेत् ज्ञानं न भवेत्। तो ज्ञानं भवत् एवं निश्चयः, तो ज्ञानं भवति चेत् आवरणं नास्ति इत्येव वक्तव्यं। यत्र आवरणमस्ति तत्र ज्ञानं न भवति, एवमेव खलु? अतः नीलार्थे आवरणकृत्यम् अवगन्तुं न शक्यते, अवगते नीलार्थे तत्र आवरणकार्यं किम्, आवरणं किम् अभवत् इति वक्तुं न शक्यते। इदानीं वस्त्रं कृष्णवस्त्रमस्ति, कृष्णवस्त्रम् इत्युक्ते सर्वे जानन्ति कृष्णवस्त्रमस्ति। इदानीं कृष्णवर्णस्य आवरणकत्वेन चिन्तनमस्माकम्, अज्ञानम् अज्ञानस्य वर्णः कः? कृष्णवर्णः इति वदन्ति सर्वे। अज्ञानस्य वर्णः कः? तम इत्युक्ते कृष्णवर्णम्, अन्धकारम्, अन्धकार इत्युक्ते कृष्णवर्णमस्ति। अतः अज्ञानस्य वर्णः कः इत्युक्ते कृष्णवर्णः इत्येव उत्तरं भवति, सर्वे एवम् अङ्गीकुर्वन्ति। वस्त्रमपि कृष्णवर्णमस्ति। यदि अज्ञानस्य कृष्णवर्णकारणतः विषयं न जानीमः इति अङ्गीकारः, तथा चेत् कृष्णवर्णं कदापि कोऽपि न ज्ञातुं शक्येत, न ज्ञातुं शक्येत। कुतः? शक्नुयात्, कोऽपि न ज्ञातुं शक्नुयात्। कारणं किम्? कृष्णवर्णत्वात्, कृष्णवर्णकारणतः एव आवरणं भवति। तत् कृष्णवर्णं तु कारणं भवति चेत् यदा बालादिकम् अस्माकं शिरसि बालादिकं सन्ति तदपि ज्ञातुं न शक्यते, एवमेव कृष्णवर्णं किमपि न ज्ञातुं शक्नुमः यदि कृष्णवर्ण अज्ञानस्य आवरणम् अङ्गीकुर्मः चेत्। अतः आवरणेन कृष्णवर्णस्य सम्बन्धः एव नास्ति इति वक्तव्यम्। आवरणं किमपि अन्यत् भवेत्, कृष्णवस्त्रेण एव आवरणं भवति इति न, कदाचित् श्वेतवस्त्रेणापि आवरणं भवति। अतः अज्ञानस्य वर्णः कृष्णः इति न ज्ञातुं शक्यते, अत्र अतिशयः नास्ति इति अवगते नीलार्थे। तत्र आवरणकृत्यम्, आवरणकृत्यमिति आवरणेन यत् कार्यं, किमपि कार्यं, तद् अवगन्तुं न शक्यते। कुतः? अवगतः इत्यतः एव। यदि कृष्णवर्णमपि सत् न अवगतं, ज्ञातं न, एवं चेत् कृष्णवर्णस्य अपि आवरणमस्ति इति वदामः। यतः कृष्णवर्णवस्त्रस्य ज्ञानं न अभवत्, न भवति, कुतः? किमपि कारणं भवेत्, कृष्णवर्ण अज्ञाने कारणं भवेत्, तत्रैव आवरणप्रवृत्तिः, तत्र आवरणं चिन्तयामः। किन्तु कृष्णवर्णज्ञाते कृष्णवर्णे आवरणस्य किं प्रवृत्ति, किं प्रवृत्तिः, कः परिणामः इति न जानीमः, न वक्तुं शक्यते। अतः एव तत्र अस्तु, अनवगते तु न तरां। यदि अनवगतम्, अनवगतं चेत् तत्र आवरणप्रवृत्तिरेव न जानीमः, आवरणप्रवृत्तिर्नास्ति। अतः अवगतेऽपि नीलार्थे आवरणस्य कृत्यं न जानीमः, अनवगतेऽपि अनवगते तु नतरां न जानीमः, नतराम् इति सुतरां न जानीमः, अतितरां न जानीमः, अत्यन्तं ज्ञानस्य अभावः, तदा वक्तुमेव न शक्यते। अतः तत्र प्रवृत्ति, आवरणस्य प्रवृत्ति का इति कथं ज्ञानं शक्यते? विषयः न ज्ञातः, अज्ञातस्य विषयस्य आवरणप्रवृत्तेः सम्बन्धः कः? अज्ञातविषये आवरणप्रवृत्तिः कथं भवति इति कथं ज्ञायते? अतः तत्रापि आवरणप्रवृत्तेः प्रमाण नास्ति। ननु अग्रे एतद्विषये प्रश्नाः संशयाः सन्ति, अनन्तरं शास्त्रार्थः। विषयकः इत्युक्ते अज्ञानं कस्य भवति, अनात्मनः भवति आत्मनः वा, अज्ञानं कुत्र तिष्ठति, आत्मनि वा अनात्मनि वा इति विषयः। अज्ञानस्य आवरणं नाम किमपि अस्ति वा न वा, अज्ञानस्य आवरणं भवति इति कथं वक्तुं शक्नुमः, आवरणस्य सम्बन्धः कः इति निश्चयः इति चिन्तनीयः विषयः। अतः अज्ञानस्य आवरणम्, अज्ञान
कुत्र तिष्ठति इति। इदानीं विचारद्वयमस्ति, द्वैविचारो भवतः अत्र, तद्विषये अग्रे प्रश्नः। ननु अवगते सति पूर्वम् आवृतमिति अवगम्यताम्? स पृष्टा पृच्छति पूर्वम्। इदानीम् एकं वस्तु अवगतम्, एकः पदार्थः अवगतः, अस्य को अर्थः? इदानीं पुस्तकं जानीमः, अस्य को अर्थः? पूर्वं पुस्तकज्ञानं नासीत्, इदानीम् अभवत् इत्यर्थः, इदानीम् अभूत् इत्यर्थः। तो तस्य अर्थः कः? अवगते सति, इदानीं वस्त्र नीलवस्त्रविषये, नीलवस्त्रे अवगते सति, ज्ञाते सति, पूर्वम् आवृतम् आसीत्, पूर्वम् अज्ञानम् आसीत्, तस्य वस्त्रस्य ज्ञानं न अभवत्। कारणं किम्? आवरणत्वात्। आवृतम् आसीत्, इदानीं ज्ञातम्। एवमेव भवति खलु यदा व्यवहारे एकं वस्तुं जानीमः, अस्य को अर्थः? इदानीं स वस्तु ज्ञातमित्यर्थः। तदा पूर्वक्षणे तद् अज्ञानमासीत्, अज्ञानस्य कारणं किम्? आवरणमिति वदामः। एवं पूर्वक्षणम् अभिप्रायः, एवं वदन्तु, तद् सर्वेषां व्यवहारे एवमेव अस्ति, सर्वे एवम् अनुभवन्ति, तदेव स्वीकुर्मः। अवगते सति इति अस्मिन् क्षणे ज्ञाते सति, पूर्व आवृतम् आसीत्, पूर्वम् आवृत्तम् आसीत् इति अवगम्यताम्, एवं स्वीक्रियताम्। अनेन किं भवति? पूर्वपक्षण अभिप्रायः कः इत्युक्ते, अनेन आवरणस्य अस्तित्वम् अङ्गीकुर्मः। तस्मिन् वस्तुनि एव आवरणस्य अस्तित्वमस्ति, आवरणमस्ति इति अङ्गीकुर्मः। पूर्वम् आवृतमासीत्, इदानीं ज्ञातम्, आवरणनिवारणेन ज्ञातम्। आवरणनिवारणं यदा जातं, तदा वस्तुनः ज्ञानं जातमिति, एवमेव भवति, एवम् अवगम्यताम् इति स्वीक्रियताम्। तत्र उत्तरं भवति न, एवं न भवति। कुतः? धारावाहिकविज्ञानगम्ये अर्थे पूर्वम् अवगतस्यापि पश्चात् अवगमदर्शनात्, पूर्वमपि अवगतत्वं, पूर्वम् अवगतेन पश्चादपि अवगमनं भवति। यदा वयम् अस्माकं समक्षे पुरतः पुस्तकं स्थापयामः, पाठस्य प्रथमक्षणादारभ्य पुस्तकमत्रैव अस्ति, एकैकस्मिन् क्षणे यदा पुस्तकं पश्यामः तस्मिन् क्षणे पुस्तकस्य ज्ञानमपि भवति, पूर्वमपि पूर्वस्मिन् क्षणे अपि ज्ञातं पुस्तकं पुनः अपि ज्ञायते, एवं भवति एव। निरन्तरधारावाहिकज्ञानगम्ये इत्यर्थे निरन्तरं ज्ञानं भवति, निरन्तरं तदेव पुस्तकं पश्यामः, अन्यं न। पूर्वक्षणे यत् पुस्तकमासीत् तदेव उत्तरक्षणे, पूर्वक्षणेपि ज्ञातम्, उत्तरक्षणेपि ज्ञातमेव, तत्रापि ज्ञानव्यवहारः भवति एव। आरम्भे अहम् एवम् अपश्यम्, इदानीम् अहम् एवं पश्यामि, तदेव धारावाहिकज्ञानगम्ये। धारावाहिकज्ञानम् इत्युक्ते निरन्तरसन्तत्या ज्ञानस्य पुनः पुनः तमेव पदार्थं तेनैव रूपेण जानीमः, विशेष अतिशयः कोऽपि नास्ति, तमेव जानीमः, निरतिशय तदेव जानीमः। अत्रापि अनुभवकः, अनुभवः पूर्वस्मिन् क्षणे ज्ञातः विषयः एव अपरस्मिन् क्षणे अपि जानीमः, तदेव विषयः, तं विषयमेव जानीमः इत्येव अनुभवः। अतः धारावाहिकज्ञानगम्ये अर्थे अत्र विषये आवरणमस्ति चेत् किं भवति? पूर्वस्मिन् क्षणे ज्ञाते विषये पुनः आवरणं भवति, अनन्तरम् उत्तरस्मिन् क्षणे तस्य निवृत्तिर्भवति, पुनः तृतीयक्षणे द्वितीयज्ञानस्य आवरणं भवति, पुनः तस्य निवृत्तिर्भवति। एवं प्रतिक्षणम् आवरण उत्पत्तिः
प्रदीक्षण आवरण निवारण प्रदीक्षण नूतन ज्ञानमिति वक्तव्य ज्ञातं किल पूर्वक्षणे अज्ञानमासीत् अनन्तरक्षणे ज्ञातम् एवं वदति चेत् अस्य को अर्थः पूर्वक्षणे ज्ञातं वस्तु पुनः आवरणेन आवृतं ज्ञानेन पुनःस्तस्य निवारणम् आवरणस्य निवारणं जातं तदेव वस्तुं जानीमः इति धारावाहिकजानगम्ये निरंतर ज्ञानोत्पत्ति आवरणोत्पत्ति आवरणनाशः इति सर्वं भवति किन्तु एतत् सर्वं अस्माकं अनुभवे नास्ति एवं प्रतीतिरेव नास्ति तमेव पदार्थं निरन्तरं पश्य इति इदानीम् इत्युक्ते इदानीमेव ज्ञातं पूर्वं न ज्ञातं इति चिन्तयामः किम् इदानीम् अहं जानामि इदानीं जानामि इति कथने पूर्वं न ज्ञातम् इति अस्ति वा न वा पूर्वं न ज्ञातं पूर्वम् आवरणमासीत् इति अस्ति वा न वा अस्ति एवम् अभिप्रायः अस्ति किन्तु तथा न पूर्व अनवगतिम् अविज्ञाय पूर्व अनवगति इत्युक्ते पूर्वक्षणे अस्य वस्तुनः अवगतिर्नासीत् इति स्मृत्वा अनन्तरक्षणे अवगति कर्तव्या भवति पूर्व अनवगतिम् अविज्ञाय पूर्व अनवगतेः विज्ञानं विना अविज्ञाय अज्ञात्वा इदानीमेव अवगतम् इदानीमेव अवगतमिति इदानीं शब्दस्य प्रयोगः तत्र स एव विषयः इदानीम् इति शब्दस्य प्रयोगः किं द्योतयति पूर्व अनवगतिं द्योतयति इति अभिप्रायः पूर्वक्षण अभिप्रायः किन्तु तदा किं स्यात् इदानीं जानामि इति यदा अनुभवः सर्वत्र पूर्व अवगति ज्ञात्वा एव भवति इति अनुभवः किन्तु तथा न पूर्व अवगतिम् अभिज्ञाय इदानीमेव अवगतमिति अवधारण अयोगात् इदानीम् जानामि इति यदा अनुभवः तस्य अर्थः भवति पूर्वं न ज्ञातः इति अत्र ज्ञानद्वयं भवति तथा पूर्वं न ज्ञातम् इति एकं ज्ञानम् इदानीं जानामि इति अन्यत् ज्ञानम् इदानीं ज्ञानद्वयं भवति एकस्मिन् काले एवं भवति किम् अस अनुभवः अस्ति वा यदा जानीमः इदानीं पुस्तकं निरन्तरं जानीमः तु निरन्तरधारावाहिकज्ञाने पूर्वपूर्वस्मिन् क्षणे पुस्तकज्ञानं नाभूत् अस्मिन्नेव क्षणे जायते इति मनसि चिन्तयामः किम् इदानीं तथाविधा ज्ञानं नास्ति अतः अयम् आरोपः भवति आपत्तिर्भवति यदा यदा इदानीम् इति ज्ञानमस्ति इदानीं जानीमः इत्येव ज्ञानमस्ति प्रतीक्षणं तदा तदा पूर्व अवगतिविज्ञानमपि भवेत् पूर्व अनवगतिविज्ञानं ज्ञानद्वयं भवति अहम् इदं पुस्तकं न ज्ञातवान् इति एकं ज्ञानं तदा इदानीम् इदं पुस्तकं जानामि इति द्वितीयं ज्ञानं ज्ञानद्वयम् एकस्मिन् काले भवेत् अतः नियमः एवं भवेत् तथा नास्ति अनुभवः इति इत्यतः अवधारणयोगात् इदानीम् एव अवगतमिति अवधारणा कदापि न भवेत् पूर्वस्मिन् क्षणे एव अनवगतिरासीत् तद् ज्ञात्वा एव तथा भवेत् इति नियमः किन्तु तथाविध अनुभवः केषामपि नास्ति अतः पूर्व अनवगति विज्ञानस्य अविज्ञानस्य वा सम्बन्धः उत्तरकालीन अवगत्या सह वक्तुं न शक्यते अतः पूर्वस्मिन् क्षणे आवरणमासीत् वस्तुनि अनन्तरक्षणे तस्य आवरणस्य निवारणमभवत् ततः ज्ञानमभवत् इति वक्तुं न शक्यते अयं क्रमः न स्वीकृतः
अनुभव इत्युक्ते वस्तु जानीमः तदेव अनुभव इदानीं प्रदीक्षणं वस्तु नैरन्तर्य धारा प्रवयः न जानीमः इति अन्यः विषयः किन्तु वस्तु जानीमः इदमेव अनुभवः अयमेव अनुभवः अतः अत्र पूर्व अपरक्षणयोः अनवगति अवगत रूपेण संबंधः नास्ति इति एव अतः पूर्वक्षणेपि वस्तुनि पदार्थे आवरणमासीत् इति प्रमाणं न इत्येव अभिप्रायः अस्य वाक्यस्य सावधानेन गन्तव्यं भवति अनन्तरं ननु पूर्वापर प्रत्यभिज्ञायां मध्ये अनवगतिरवगम्यत इति अनन्तरम् इदानीं शब्दद्वयं प्रयुक्तं पूर्व अवगति इति पूर्व शब्दः पूर्वक्षण शब्दः इदानीं शब्देन अनन्तर अवगतिः पूर्व अनवगतिः अनन्तर अवगतिः इति पूर्व उत्तरक्षणं द्वयमस्ति पूर्व उत्तरक्षणयोः मध्ये किमपि भवेत् एवं मध्ये किमपि नास्ति चेत् पूर्वोत्तरसम्बन्धः न भवति अतः पूर्व अपर प्रत्यभिज्ञायां यथा यथा यदा यदा पूर्वापर प्रत्यभिज्ञा भवति यथा यथा येन प्रकारेण पूर्वापर प्रत्यभिज्ञा भवति पूर्व अपरः इति व्यवहारः पूर्वः अपरमिति तत्र पूर्वापर प्रत्यभिज्ञायां प्रत्यभिज्ञायाम् इत्युक्ते पूर्वक्षणे अवगतमेव उत्तरस्मिन् क्षणे अपि अवगतं भवति इति यदि वदामः पूर्वक्षणे इति सिद्धान्तानुसारेण इदं चर्चायां सिद्धान्तानुसारेण पूर्वक्षणे अवगतमेव धारावाहिकस्थले पूर्वक्षणे अवगतमेव उत्तरस्मिन् क्षणे अपि पश्यामः किन्तु मध्ये किं भवति अतः पूर्वक्षणे अवगतस्य उत्तरक्षणे ज्ञानस्य आवश्यकता का एवं पृच्छामः पूर्वक्षणे अवगतं वस्तु किमर्थम् उत्तरक्षणे पुनः पश्यामः तदेव अस्तु पूर्वक्षणात् ज्ञानेन एव अलं भवति पर्याप्तं भवति पुनः उत्तरस्मिन् क्षणे ज्ञानस्य आवश्यकता का किमर्थं किं प्रयोजनं ज्ञानस्य अतः पूर्वक्षणज्ञानमेव ज्ञानमस्तु प्रतिक्षणं परिवर्तनं किमर्थं धारावाहिकं अस्य प्रयोजनं किम् एकस्मिन् ज्ञाने जाते सर्वं ज्ञातं भवति एव वस्तुना ज्ञानं भवति अतः पुस्तकज्ञानं प्रथमक्षणे अभवत् यदा पुस्तकस्य दर्शनं अभूत् तस्मिन्नेव क्षणे पुस्तकज्ञानमपि अभूत् अतः पुनः पुनः तस्य ज्ञानव्यवस्था मास्तु किन्तु पूर्वक्षणवद् उत्तरस्मिन् क्षणे अपि तस्यैव ज्ञानं भवति चेत् मध्ये किमपि वृत्तम् आवृत्तं किमपि अभवत् इति चिन्तनीयं भवति अन्यथा पूर्वक्षणज्ञानेनैव कार्यं सिद्धमिति उत्तरस्मिन् क्षणज्ञानस्य प्रयोजनं भवति न भवति प्रयोजनं किमपि नास्ति अतः मध्ये किमपि अभवत् इति वक्तव्यं तदा पूर्व उत्तरक्षणे प्रथमक्षणे ज्ञानम् उत्तरस्मिन् क्षणेपि ज्ञानं किमर्थम् एकस्मिन्नेव ज्ञाने सिद्धे कार्यं सिद्ध्यति चेत् अपरज्ञानस्य प्रयोजनं नास्ति इति अभिप्रायेण प्रश्नः ननु पूर्वापरप्रत्यभिज्ञायां पूर्वापरक्षणयोः प्रत्यभिज्ञा यदा जायते प्रत्यभिज्ञायां पूर्वक्षणापरक्षणस्य प्रत्यभिज्ञा यदा इत्युक्ते यतः कारणं किमिति अपरक्षणम् इति कदा वदामः अयम् इदम् अस्मिन् क्षणे कार्यं भवति अस्मिन् क्षणे इति एतत् शब्दप्रयोगस्य तात्पर्यं किम् पूर्वक्षणं स्मृत्वा एव अस्मिन् क्षणे इति वदामः इति अभिप्रायः अतः इदानीं जानामि अस्य को अर्थः तदानीं न ज्ञातवान् इत्यर्थः तदानीं न ज्ञातवान् इति स्मृत्वा इदानीं जानामि इति वदति अत एव पूर्वक्षणस्य प्रत्यभिज्ञा उत्तरस्मिन् क्षणे भवति एव तदेव पूर्वोत्तरक्षणयोः सम्बन्धः जायेत न चेत्
तस्य तदानिम इदानिम कदानिम इत्यादि प्रयोग शब्दस्य प्रयोग एव न भवति। हाँ यद कथम भवेत् तदा यदा तदा कदा इत्यादि शब्दानां प्रयोगः संबंधेनैव भवति प्रत्यविज्ञेय भवति। यदा न ज्ञातवान् तदा न ज्ञातवान् किन्तु इदानीं जानामि एतस्मिन् काले जानामि। अतः पूर्वोत्तरक्षणयोः प्रत्यविज्ञायां प्रत्यविज्ञा अस्ति अस्ति चेत् मध्ये अनवगतिः अवगम्यते। इदानीं मध्ये किमपि वक्तव्यं भवति। यदा ह्यस्तने देवदत्तम् अपश्यम् ह्यस्ते ह्यस्तने देवदत्तम् अहम् अपश्यम् ह्यस्तन कालः अतीतः कालः अद्य तमेव देवदत्तं पश्यामि इति अनुभवः प्रत्यविज्ञायं भवति। यमेव देवदत्तम् अपश्यम् तमेव देवदत्तम् अद्य पश्यामि इति अनुभवस्य को अर्थः। अत्र मध्ये रात्रे व्यवधानमस्ति रात्रिकालस्य व्यवधानमस्ति अत एव ह्यस्तने अपश्यम् अद्य पश्यामि इति ह्यस्तनात् पृथक् कालः अद्य शब्देन निरूप्यमाणकालः पृथक् कालः भवति। अत एव तयोः सम्बन्धः मध्यवर्ती रात्रिद्वारा भवति। रात्रिरस्ति इति कृत्वा मध्ये किमपि अस्ति अन्यथा तत्र ह्यस्तनव्यवहारः अद्यतनव्यवहारः न भवति। ह्यस्तनव्यवहार अद्यतनव्यवहारयोः कारणं किम् इत्युक्ते मध्यवर्ती रात्रि एव कारणं भवति रात्रेरस्तित्वम् एवमेव अत्रापि भवति इति आशयः ज्ञातं किम्। हाँ तर्हि पूर्वक्षणे पूर्वक्षणमस्ति उत्तरक्षणमपि अस्ति पूर्वोत्तरक्षणव्यवधानाय मध्ये किमपि भवेत् मध्यक्षणं किमपि भवेत् मध्ये किमपि अस्ति चेत् तदेव पूर्वोत्तरव्यवधानं भवति। यदा अन्तर्बहिर्व्यवधानं केन भवति मध्यवर्ती भित्त्यादिद्वारा भवति। हाँ अन्यथा कथं भवेत्। अतः इदानीं पूर्वापरप्रत्यविज्ञायां मध्ये किं भवेत् पूर्वक्षणे अवगतिः उत्तरक्षणे अपि अवगतिः मध्ये किं भवेत् अनवगतिः भवेत्। यदा ह्यः दिनमासीत् सूर्यप्रकाशः आसीत् अनन्तरं रात्रिरभवत् पुनः अद्यापि सूर्यप्रकाशः इदानीं ह्यः अद्य इति व्यवहारे दिनस्य सूचना अस्ति सूर्योदयस्य सूचना अस्ति सूर्यप्रकाशस्य सूचना अस्ति मध्ये तद् विपरीतं ततः अत्यन्तविपरीतं रात्रे सूचना भवति अत एव व्यवधानं भवति। अन्यथा सर्वदा सूर्यप्रकाशः एव भवति चेत् तदा वक्तुं न शक्यते ह्यस्तन अद्यतनव्यवहारः न भवति। अतः मध्ये ह्यस्तन अद्यतन स्वभावात् विपरीतं किमपि भवति स्वभावात् स्वभावं वैपरीत्यमेति यथा यत्र यदि तु वैपरीत्येन किमपि भवति तत्र रात्रिरेव वैपरीत्येन भवति। एवमेव अत्रापि पूर्वक्षणे अवगतिः उत्तरक्षणेपि अवगतिः मध्ये अनवगतिः एवं चेत् सम्यक् भवति अन्यथा पूर्वक्षण उत्तरक्षणयोः प्रत्यविज्ञाभावः इति। पश्यन्तु कथं कियत् सूक्ष्मतया ते विचारं कुर्वन्ति इति मध्ये अनवगतिरवगम्यते इति अनवगतिरवगम्यते अतः सा अनवगतिः आवरणं सूचयति आवरणं विना अनवगतिः न भवति। इदानीम् अनवगतिः कुत्र जाता पुस्तके एव जाता पूर्वक्षणज्ञातं पुस्तकम् उत्तरक्षणे पश्यामि अस्य अर्थः पूर्वक्षणानन्तरम् उत्तरक्षणे अनवगतिरासीत् उत्तरक्षणात् पूर्वम् अनवगतिरासीत् मध्ये अनवगतिः अनन्तरम् उत्तरक्षणे पश्यामि एवमेव सम्यक् भवति सम्यक् ज्ञानं भवति युक्त्या तथैव भवति इति। किन्तु न एवमपि न प्रत्यविज्ञा अनुपपत्तिः मध्ये अनवगतिं साधयति धारावाहिकेऽपि आत्मनि सदा अवगते तद्दर्शनात्।
भवदा यदुक्तं तद सम्यक् न। भवदा उक्तं पूर्वोत्तरक्षणयोः प्रत्यभिज्ञया प्रत्यभिज्ञा मध्ये अनवगतिम् आवरणं साधयति। तमेव पदार्थं स्वीकृत्य पदार्थ व्यत्ययः न अभवत्। स एव पदार्थः तद्रूपः एव पदार्थः अनन्तरक्षणे अपि पश्यति। एवं स्थले एतादृशस्थले प्रत्यभिज्ञा अनुपपत्तिः प्रत्यभिज्ञा अनुपपत्तिद्वारा मध्ये अनवगतिं साधयति इति न। अत्र पूर्ववादिना प्रत्यभिज्ञा पूर्वापरप्रत्यभिज्ञा अस्ति। पूर्वापरप्रत्यभिज्ञा मध्ये अनवगतिं सूचयति साधयति इत्युक्तं, किन्तु तथा न। प्रत्यभिज्ञा अनुपपत्तिद्वारा अर्थापत्तिप्रमाणमस्ति। प्रत्यभिज्ञा भवति इदानीं मध्ये अनवगतिः अज्ञानं न चेत् प्रत्यभिज्ञा न भवेत्, प्रत्यभिज्ञायाः आवश्यकता नास्ति। अतः प्रत्यभिज्ञानुपपत्त्या मध्ये अनवगतिं साधयति इति विचारः भवतः अभिप्रायः सम्यक् नास्ति। कुतः इत्युक्ते अन्यत्र दृष्टान्तं पश्यतु, आत्मनि पश्यतु। धारावाहिकेऽपि आत्मनि, इदानीम् आत्मा निरन्तरमस्ति वा न वा? आत्मनः कदापि अभावः अनुभूयते वा? चिन्तयितुमन् अपि न शक्नुमः। इदानीम् आत्मनः अभावः इत्युक्ते किं भवेत्? इदानीं प्रातःकाले आत्मा आसीत्, अतः वयं जीवन्तः स्मः। अनन्तरम् अनन्तरक्षणे आत्मा अम्रियत, आत्मनः मरणम् अभवत्। तदा किं भवति? मध्ये जीवनं मरणं च तदा भवेत्, आत्मनः अस्तित्वम् अङ्गीकारे। तथा एका स्थितिः। अन्या तु प्रथमक्षणे अहमस्मि इति ज्ञातम्, अनन्तरक्षणे अहमेव मां विस्मृतवान्, अनन्तरं पुनः अहं जानामि, एवं भवेत्। तथापि अनुभवान् आत्मनः स्वस्य विस्मृतिः कदापि न, स्वयं स्वं न विस्मरति, एवमेव अनुभवः सर्वेषाम्। अतः धारावाहिकेऽपि आत्मनि, आत्मनः ज्ञानं नैरन्तर्येण भवति, मध्ये आत्मा आत्मनः इतरत् किमपि नास्ति। मध्ये आत्मा आत्मसम्बन्धि भिन्नं किमपि आगतमिति नास्ति। अतः धारावाहिकेऽपि आत्मनि सदावगते सदावगतिरूपः, आत्मनस्वरूपमेव अवगतिरस्ति। अतः सुषुप्त्यादि अवस्थायामपि सुषुप्तिसमाध्यादि अवस्थायामपि आत्मनः अभावः न जायते। आत्मनः ज्ञानं तु तत्रैव अस्ति, तत्रापि अस्ति। यतः जागृति पुनः उत्थाने अहम् अप्स्वाप्सं न किञ्चित् अवेदिषमिति वदामः। अतः आत्मनः अनुभवः तत्रापि आसीत्। अतः सदा अवगते आत्मनि, धारावाहिके आत्मनि अपि ज्ञानदर्शनात्। कथम्? अहमस्मि, अहम् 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 इति पुनः पुनः तज्ज्ञानप्रस्फुरणं भवति। प्रतिबोधविदितं मदम् अमृतत्वं हि विन्दते, प्रतिबोधं तस्य ज्ञानं भवति, बोधं बोधं प्रति। अत एव धारावाहिकेऽपि नैरन्तर्यज्ञानस्वरूपे सदा अवगते आत्मनि अपि प्रत्यभिज्ञादर्शनात्। तद्दर्शनात् इत्युक्ते प्रत्यभिज्ञादर्शनात्। अहमेव श्वः आसम्, अद्य अहमस्मि इत्येव अनुभवः। प्रातःकाले अहमभूवम्, इदानीम् अहमस्मि। प्रत्यभिज्ञायाः भेदः नास्ति। अतः नैरन्तर्यज्ञानस्थले आत्मनः ज्ञाने अपि प्रत्यभिज्ञा भवति एव, प्रत्यभिज्ञा नास्ति इति वक्तुं न शक्यते। अतः प्रत्यभिज्ञा अन्यथा अनुपपत्त्या मध्ये आवरणमस्ति इति वदितुं न शक्यते। प्रत्यभिज्ञा अन्यथा अनुपपत्त्या अर्थापत्त्या एवं न भवति। कुत इत्युक्ते प्रत्यभिज्ञायाः अन्यथा सिद्धे। प्रत्यभिज्ञा
मध्ये अनवगतिं विहायापि सिद्ध्यति एवं आत्मनि दृष्टत्वात्। इदानीं आत्मनः ज्ञानं कदाचित् न भवति इति कोऽपि न स्वीकरोति, आत्मवादिनः कोऽपि न स्वीकरोति। आत्मनः ज्ञानं कदाचित् न भवति, कदाचित् भवति इति। किन्तु नैयायिकाः वदन्ति यदा आत्ममनसंयोगः जायते तदा चैतन्यम् उत्पद्यते इति तेषाम् अभिप्रायः। आत्मा नास्ति इति न अभिप्रायः, चैतन्यम् आत्मनः गुणः तदुत्पद्यते, तदन्यः विषयः। किन्तु आत्मा नास्ति इति न वदन्ति ते, आत्मा अस्ति, आत्मा तु अस्ति किन्तु चैतन्यं तु आत्ममनसंयोगात् उत्पद्यते इति तेषाम् अभिप्रायः नैयायिकवैशेषिकानां। किन्तु अत्र तु आत्मनः अस्तित्वे आत्मज्ञानमेव प्रमाणमिति नित्यात्मवादिनः, नित्यात्मज्ञानवादिनः एवे सदा अवगते तद्दर्शनात्। ओ एवं चेत् किं भवेत्? अन्यः प्रश्नः, इदानीं शास्त्रार्थः प्रचलति, इदानीं मध्ये अवगति अनवगतिरस्ति वा न वा इति, अनवगतिः कुत्र चिन्तनीया, आवरणं कुत्र अस्ति, अज्ञानं कुत्र अस्ति इति विचारः मध्ये न विस्मरन्तु, विषयः कः इति। इदानीं मध्ये अनन्तरं प्रश्नः, मध्ये ज्ञानस्मृति अभावात् अनवगतिरवगम्यत इति चेत्, एवं वदतु, धारावाहिकस्थलेपि आत्मनः धारावाहिकस्थलेपि निरन्तर अवगतिस्थलेपि मध्ये येन केनापि प्रकारेण एवं चिन्तनीयं भवति। किं मध्ये पूर्वोत्तरक्षणयोः मध्ये, मध्ये इत्युक्ते पूर्वोत्तरक्षणयोः मध्ये इति चिन्तनीयं। ज्ञानस्मृति अभावात्, ज्ञानस्मृतेः अभावः, ज्ञानमस्ति इति स्मृतिर्नास्ति, अहमस्मि इति स्मृतिर्नास्ति, ज्ञानस्मृत्योः द्वयोरपि अभावात्, ज्ञानस्मृति अभावात् न न तथा, ज्ञानस्मृति इत्युक्ते ज्ञानस्मृत्योः इति द्वयं न, ज्ञानस्य स्मृत्योः अभावात् इति वत्। अत्र षष्टिसमासः ज्ञानजन्या स्मृतिः ज्ञानस्मृतिः इति वक्तव्यम्। अत्र ज्ञानशुद्धिशब्दस्य ज्ञानं स्मृतिश्च पृथग् न, ज्ञानजन्या स्मृतिर्नास्ति, ज्ञानानन्तरस्मृतिर्भवति। इदानीं ज्ञानजन्या स्मृतिर्नास्ति मध्ये, तद एव अनवगतिरवगम्यते। ज्ञानजन्या स्मृतिरभ नास्ति चेत् किं भवति? अनवगतिरेव, नष्टो मोहस्मृतिर्लब्धः, स्मृतिर्लब्धा त्वत्प्रसादात् मयाच्युता इति अर्जुनेन उक्तं तदेव। ज्ञानस्य स्मृतिरिदानीम् आगता, पूर्वं ज्ञानमासीत् किन्तु स्मृतिर्नास्ति, यदा सर्वं अपठामः किन्तु इदानीं न स्मरामः, यत्किञ्चित् पठितवन्तः ज्ञातवन्तः इदानीं न स्मरामः, न स्मरामः इत्यर्थः ज्ञानमस्ति नास्ति इत्येव अर्थः। अतः अहमहमिति आत्मनः ज्ञाने अपि मध्ये ज्ञानस्मृति अभावः स्वीकरणीयः, तदेव अहमहमिति पुनः पुनः भवति। अतः अन्यथा अहम् इति एकमेव भवेत्, किन्तु तथा न, पूर्वक्षणे उत्तरक्षणे निरन्तरम् अहमहमिति प्रत्ययः। अतः ज्ञानस्मृति अभावात्, ज्ञानस्मृति तदानीं ज्ञानमासीत् इति स्मृति अभावात्, मध्ये कुतः? मध्ये पूर्वक्षणे आसीत्, उत्तरस्मिन् क्षणे अस्ति, किन्तु मध्ये आसीत् इति स्मरण अभावात् तत्र अनवगतिरस्ति इति वक्तव्यम्। यदि मध्ये इति किं, पूर्वोत्तरक्षणसाधनाय मध्ये किमपि स्वीकर्तव्यम्, अन्यथा पूर्वोत्तरव्यवहारः न भवति इति आशयः। तेनैव अत्र शास्त्रार्थः, पूर्वोत्तरक्षण इति भेदः अङ्गीक्रियते चेत् मध्ये किमपि अवश्यं भवेत्। मध्ये अनवस्थिते पूर्वोत्तरक्षणसम्बन्धः नास्त्येव इति कृत्वा एकमेव क्षणं भवेत्, पूर्वक्षण उत्तरक्षण इति नास्ति। यदा घटिकारं पश्यामः किं भवति, एकैकस्मिन् सेकेण्ड् सूचिका प्रचलति, सूचिका किं करोति, एकक्षणं एकसेकेण्ड् एकक्षणं तत्र तिष्ठति, अनन्तरमेव चलति, तदेव चलनं पश्यामः। यदि न तिष्ठति चेत् चलनमपि न भवेत्। एवमेव तिष्ठति, तिष्ठत्येव इति तथापि चलनं न भवति। अतः एकं क्षणं तिष्ठति, क्षणं तिष्ठति, अनन्तरं प्रचलति,
अतः एव तत्र सूचिकां तदेव पश्यामः। एवमेव भवेत् पूर्वक्षणे उत्तरक्षणे अनयोः सम्बन्धः इति मध्ये स्थगनं यदा सूचिकायाः स्थगनं तथैव पूर्वक्षणे ज्ञानम् उत्तरक्षणेपि ज्ञानं मध्ये ज्ञानस्य अभावः एवं भवेत् एवं भवति चेत् सम्यक् भवति। अत एव प्रश्नः मध्ये ज्ञानस्मृति अभावात् अनवगतिः अवगम्यत इति चेत् अनवगतिरस्ति आवरणमस्ति इति स्वीक्रियतां न न पश्यतु इदानीं मुख्यः विषयः अवगतेऽपि स्मृतिनियम अभावात् एवं भवति यत्र यत्र ज्ञानं भवति तत्र सर्वत्र स्मृत्या अपि भवितव्यम् इति न कदाचित् ज्ञाने जातेऽपि स्मृतिर्न भवति स्मृति अन्या प्रक्रिया स्मृतेः प्रक्रिया अन्या भवति ज्ञानस्य प्रक्रिया अन्या भवति ज्ञाने जातेऽपि स्मृतिर्न भवति एवं दृष्टं लोके अतः अवगतेऽपि स्मृतिनियम अभावात् इदानीम् आत्मनः निरन्तरज्ञानमस्ति आत्मा तु ज्ञानस्वरूपः तत्र ज्ञान अभावः न कल्प्यते तथापि आत्मनः स्वरूपरूपेण स्मृतिर्नास्ति निरन्तरज्ञानेऽपि स्मृतिर्कदाचित् न भवति अतः एव पश्यन्तु वयं बहूनि वस्तूनि पश्यामः एकस्मिन् काले बहूनि वस्तूनि पश्यामः निरन्तरमपि पश्यामः इदानीं तद्विषये यदि पृच्छति कोऽपि इदानीं प्रतिदिनम् अत्र आगत्य अत्रैव उपविशामः बहिर्गत्वा कोऽपि पृच्छति कति आसनानि अत्र सन्ति इति पृच्छति चेत् न वक्तुं शक्नुमः यद्यपि प्रतिदिनं संवत्सरपर्यन्तं पश्यामः वर्षेभ्यः पश्यामः तदापि कोऽपि पृच्छति कति आसनानि भवतः तत्र महाकक्षे कति आसनानि सन्ति इति पृच्छति चेत् पश्यामः एकवारं गणयित्वा वदामि इति उत्तरं भवति अनन्तरं गणना अपि भवति तदनन्तरम् उत्तरं भवति अतः ज्ञाने जातेऽपि कदाचित् स्मृतिर्न जायते तथैव इदानीम् आसनं न अपश्याम इति न आसनं पश्याम एव किन्तु ज्ञानं स्मृतिर्नास्ति कति सन्ति इति स्मृतिर्नास्ति एवमेव भवति प्रचुरतया यत्र ज्ञानं भवति तत्र विशेष अवगतिर्न भवति चेत् स्मृति न तिष्ठति स्मृतेः सम्बन्धः न भवति अत्र स्मृतिनियम अभावात् अवगतेऽपि वस्तूनि स्मृतिनियम अभावात् आत्मसम्बन्धि स्मृतिर्न भवति इति निश्चयः अग्रे पुनः तत्र प्रश्नः एवम् अग्रे प्रश्नः प्रचलति ॐ पूर्णमधः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम्।